आत्मीयाः सुहृदः अन्नासम् आत्मीयाः सुहृदः संस्कृतबान्धवाः प्राचीनम् एकं वचनमस्ति यथा पुष्पस्य यथा वृक्षस्य संपुष्पितस्य दूरात् गन्धो वाति। यथा संपुष्पितः वृक्षः भवति तदानीं तस्य गन्धः सर्वत्र प्रसरति। सुगन्धयुक्तः वृक्षः अत्र अस्ति, पुष्पाणि अत्र सन्ति इति केनापि घोषणीयं नास्ति। तस्य सुगन्धस्य प्रसारः सर्वत्र भवति। तस्मादेव जनाः जानन्ति अयं सुपुष्पितः सुगन्धयुक्तः वृक्षः अत्र अस्ति। तथा अस्य वर्गस्य सुगन्धः भारतपर्यन्तम् आगतः। तस्य सुगन्धस्य आघ्राणनात् आकृष्टः अहं भारतात् अत्र आगतवान्। अत्र सत्याः सन्ति, अयनानि सन्ति, गुणाः सन्ति, अर्थाः सन्ति, प्राणाः सन्ति, रुचयः सन्ति। एवं बहुविधाः सुहृदः अत्र मया दृष्टाः। अस्माकं सर्वेषां सम्पर्कतन्तुः कः? संस्कृतभाषा, तत्र सन्देहः नास्ति। केवलं संस्कृतभाषा न, अपि तु संस्कृतसम्भाषणम् अस्मान् सर्वान् एकत्र आनीतवत्। यदि संस्कृतसम्भाषणं न स्यात् तर्हि वयं सर्वे अत्र आगतवन्तः न स्यामः। अथवा संस्कृतभारती एव अमेरिकादेशे न अभविष्यत्। वयं सर्वे मणयः एव पृथक् पृथक् स्मः। अस्मान् सर्वान् मालाकारेण बध्नाति संस्कृतसम्भाषणम्। यदि जाह्नवी वर्गे मीमांसाशास्त्रं पाठ्यते, तर्कशास्त्रं पाठ्यते, व्याकरणशास्त्रं पाठ्यते इति अत्र कार्यकर्तारः घोषितवन्तः स्युः तर्हि अस्मासु 10 जनाः अपि आगतवन्तः न स्यामः। ये मीमांसाशास्त्रं तर्कशास्त्रं तत् किमपि न अवगम्यते, तत्र गमनेन किं प्रयोजनं, वृथा धनव्ययः इति चिन्तयित्वा वयं प्रायः न आगतवन्तः एव स्यामः। किन्तु अत्र सम्भाषणमस्ति, सरलमस्ति इति भावः अस्मासु अस्ति। तस्मात् वयं सर्वे एतावता प्रमाणेन अत्र उपस्थिताः स्मः। एवं अस्माकं सर्वेषाम् आगमनस्य उद्देशः अथवा संस्कृतभारत्याः विकासस्य मूलं कारणं सम्भाषणमेव। आयुर्वेदे निदानम् इति एकः शब्दः अस्ति। माधवनिदानम् अथवा रोगनिदानम् इति। निदानम् इति अल्पप्राणः दकारः। वैद्याः, आधुनिकवैद्याः अत्रापि बहवः सन्ति, ते निदानं न पश्यन्ति। ज्वरः अस्ति वा औषधं ददातु, शिरोवेदना अस्ति वा औषधं ददातु इति वदन्ति। किन्तु आयुर्वेदवैद्याः एवं न कुर्वन्ति। ज्वरः अस्ति वा ते वदन्ति ज्वरः रोगः न, तस्य निदानम् अन्यदस्ति। तत् किमिति पश्यन्ति, निदानस्य निमित्तम् औषधं यच्छन्ति, तस्मात् ज्वरादयः अपगच्छन्ति।
वयं चिन्तयामः आयुर्वेद औषधं स्वीकुर्मः चेत् शीघ्रं ज्वरः न अपगच्छति। यतः वैद्यः चिन्तयति सः निदानस्य अन्वेषणं करोति, न तु ज्वरः अस्ति तस्य निमित्तम् औषधम् इति न चिन्तयति। एवं निदानं ज्ञातव्यं, तदनन्तरं चिकित्सा करणीया। एवमेव अस्माकं सर्वेषाम् आगमस्य निदानम् अस्ति संस्कृतसम्भाषणं। तदेव संस्कृतभाषायाः रक्षणस्यापि निदानं, तन्नाम मूलकारणं तदेव। यदि सम्भाषणं न स्यात् तर्हि संस्कृतभाषा न जीवेत्। एषा संस्कृतभारत्याः विश्वासः। इतः पूर्वं संस्कृतभाषायाः स्वातन्त्र्यपूर्वतनकथाम् अहं विस्तारयितुं न इच्छामि। स्वातन्त्र्योत्तरकाले यदि पश्यामः, संस्कृतज्ञाः पूर्वमपि बहवः आसन्, इदानीमपि बहवः सन्त्येव। किन्तु ते सर्वे किं चिन्तितवन्तः? अध्ययनम् अध्यापनं, शास्त्रस्य पठनं, शास्त्रस्य पाठनम्, एतानि कुर्मः चेत् संस्कृतभाषायाः रक्षणं भविष्यति इति। किन्तु एतत् स्वातन्त्र्यकालः। ततः पूर्वं तत्रापि प्रायः सहस्राधिकवर्षाणि यावत् एषा धारा, चिन्तनधारा आसीत्, एतत् चिन्तनम् आसीत्। तस्मात् भाषायाः महान् ह्रासः जातः। एकं लघु उदाहरणं वदामि। व्याकरणं ये किञ्चित् जानन्ति ते अवगन्तुं शक्नुवन्ति। धातवः भवन्ति, यथा पठति इति एकः धातुः, एवमेव गच्छति इति एकः धातुः। व्याकरणे धातोः अर्थनिर्देशः क्रियते। यथा गच्छति गमृगतौ, सरति सृगतौ, अटति अटगतौ इति एवं धातोः अर्थनिर्देशः क्रियते। एवं अटगति अटगतौ तर्हि गत्यर्थकः, गमृगतौ सः गत्यर्थकः, सृगतौ सः गत्यर्थकः इति वदामः। गच्छति इत्यस्य एकः अर्थः, अटति इत्यस्य अन्यः अर्थः, सरति इत्यस्य अन्यः अर्थः। एवं गत्यर्थः गत्यर्थः इति वयं वदामः। सर्वेषां समानः अर्थः न। अटति सरति गच्छति बहवः गत्यर्थकाः सन्ति। एकैकस्यापि गत्यर्थकस्य एकैकः अर्थः अस्ति। व्याकरणे धातुपाठे ये 2000 धातवः सन्ति, तेषु 1200 धातवः गत्यर्थकाः सन्ति। इदानीमपि तेषां धातूनां गत्यर्थः अगत्यर्थः इति पाणिनिना निर्दिष्टः दृश्यते। तेषाम् अर्थाः के? गत्यर्थ इति सामान्येन उक्तवान्, किन्तु यथा गच्छति अटति सरति इत्यादीनाम् अर्थाः विद्यन्ते, तथा गत्यर्थकानां बहूनाम् अर्थभेदः आसीत्। किन्तु सा कः अर्थभेदः इति इदानीं ज्ञातुं न शक्नुमः। धातुपाठे गत्यर्थकाः एतावन्तः धातवः सन्ति इति वदामः। तस्मात् 1200 धातवः ये आसन् ते व्यवहारे आसन्, विभिन्नाः प्रयोगाः आसन्। ते प्रयोगाः अद्यत्वे न लभ्यन्ते। काव्येषु क्वचित् केचन प्रयोगाः लभ्यन्ते इति विहाय बहूनां गत्यर्थकानां धातूनाम् अर्थम् अद्य वयं ज्ञातुं न शक्नुमः। तस्य तात्पर्यं किम्? एतावन्तः गत्यर्थकाः धातवः दिवङ्गताः सन्ति। तेषां शरीरमात्रं दृश्यते, गत्यर्थः गत्यर्थः इति दृश्यते, किन्तु सः धातुः कथं प्रयोक्तव्यः इति वयं न जानीमः। पाणिनेः या व्यवस्था अस्ति तत्र धातुः अतिमुख्यभूतः भवति। धातुम् अवलम्ब्य अनन्तकोटिशब्दान् निर्मातुं व्यवस्था पाणिनिना कल्पिता। तस्य मूलभूतः आधारः, यथा लोके यावन्ति वस्तूनि सन्ति तेषां मूलभूताः भवन्ति अणवः, अटम्स्। ते बहु न सन्ति, 100 प्रायः स्युः, 90-100 सन्ति।
तेषां मिश्रणतः एतावन्ति वस्तूनि लोके दृश्यन्ते। एवमेव धातवः ये सन्ति तान् अवलम्ब्य कोटिशब्दाः निर्मातुं शक्याः। एवञ्च एकं धातुम् अवलम्ब्य लक्षशः शब्दाः निर्मिताः भवन्ति। 200 ये गत्यर्थकाः धातवः सन्ति तेषु इदानीं बहवः धातवः दिवङ्गताश्चेत् कियन्तः शब्दाः दिवङ्गताः स्युः चिन्तयतु। वयं चिन्तयामः अध्ययनात् अध्यापनाच्च भाषायाः रक्षणं भविष्यति, किन्तु एतेन क्रमेण भाषायाः ह्रासः जायमानः। या कापि भाषा अध्ययनात् अध्यापनाच्च न स्थिता जगति उदाहरणं नास्ति। अस्माकं मातृभाषा पश्यन्तु, तेलुगु, तमिळु, कन्नड, मलयाळं, हिंदी, मराठी सर्वमातृभाषा पश्यन्तु। ताः किमर्थं जीवन्ति? यतः ताः सम्भाषणरूपाः सन्ति इति एकं कारणं। द्वितीयं कारणमस्ति एकैकस्याः भाषायाः एकैकः भूखण्डः अस्ति। इदानीं मराठी भाषायाः महाराष्ट्रमस्ति, तमिळ् भाषायाः तमिळ्नाडु राज्यमस्ति, तेलुगु भाषायाः आन्ध्रराज्यमस्ति, हिंदी भाषायाः अन्यानि राज्यानि सन्ति, वङ्गभाषायाः वङ्गप्रदेशः अस्ति, पञ्जाबी भाषायाः पञ्जाब् राज्यमस्ति। एवम् एकैकस्याः भाषायाः एकैकं राज्यमस्ति, तस्याः भाषायाः भाषितारः सन्ति। एवं कारणद्वयेन भाषा जीवति। जगति या सर्वाः भाषाः सन्ति तासां सर्वासामपि एषा व्यवस्था। किन्तु संस्कृतभाषायाः भूखण्डः नास्ति। यद्यपि संस्कृतं समग्रे भारतदेशे अस्ति, अमेरिकादेशे अपि तत्र तत्र अस्ति, किन्तु स्वकीयः भूखण्डः नास्ति। भूप्रदेशदृष्ट्या वयं परावलम्बिनः। वयं कर्णाटके स्मः, महाराष्ट्रे स्मः, आन्ध्रे स्मः, मध्यप्रदेशे स्मः, देहल्यां स्मः, जम्मूप्रदेशे स्मः, किन्तु स्वतन्त्रः भूखण्डः नास्ति। तर्हि एकः आधारः अस्माकं नास्ति। द्वितीयः आधारः भाषितारः। वयं तु संस्कृतज्ञाः किं चिन्तितवन्तः? सम्भाषणं किमर्थम्? अध्ययनम् अध्यापनं च पर्याप्तम् इति तत्कालीं कृतवन्तः। एवञ्च द्वितीयः आधारः वयं भवितुमर्हामः, किन्तु तम् आधारं न कल्पितवन्तः। तर्हि आधारद्वयं विना संस्कृतभाषा कुत्र तिष्ठेत्? एकमेव स्थलमस्ति, त्रिशङ्कुस्वर्गः अस्ति। त्रिशङ्कुस्थितिः भवितुमर्हति। किन्तु वयं संस्कृतज्ञाः एतां स्थितिं नावगतवन्तः एव। अस्माकं तु यावदस्ति त्रैलोक्ये चर्मकमुखोद्भवः यावद्वारामचरितम् इति वयं वदामः। यावच्चन्द्रदिवाकरो संस्कृतभाषा स्थास्यति इति श्लोकं वयम् उक्तवन्तः। भगवान् सर्वदापि प्रयत्नं पश्यति। यदि प्रयत्नः अस्ति अनुग्रहः अस्ति, यदि प्रयत्नः नास्ति स वदति अनुग्रहः नास्ति, कस्मैपि न ददाति, फ्री नास्ति। भवतः प्रयत्नः अस्ति वा, भगवान् अनुग्रहं पुनः पुनः करोति। यदि प्रयत्नः नास्ति तर्हि वदति गच्छ, अनुग्रहः नास्ति, फ्री न लभ्यते भगवतः अनुग्रहः। वयं चिन्तयामः भगवती सरस्वती, भगवान् देवः अस्माकम् अनुग्रहं करिष्यति, यतः वयं पूजां करिष्यामः। अतः संस्कृतभाषायाः रक्षणम् अस्माभिः करणीयमासीत्। वयं किं कृतवन्तः? संस्कृतभाषायाः लाभान् स्वीकुर्वन्तः संस्कृतभाषा यावच्चन्द्रदिवाकरं स्थास्यति इति श्लोकान् उक्तवन्तः। एतस्मात् किम् अभवत्? संस्कृतस्य ह्रासः महता प्रमाणेन जातः अस्ति, जायमानः अस्ति। अध्ययनम् अध्यापनञ्च सर्वकारस्य व्यवस्थाम् अवलम्बते। एकः सर्वकारः आगच्छति, भाषां निष्कासयतु इति वदन्तु। वयं बहुधा जानीमः। पूर्वतनसर्वकारः आसीत्, जर्मन् भाषा केन्द्रीयविद्यालयेषु स्थापितवान्। किमर्थं? तस्य इच्छा तावदेव। अन्यः सर्वकारः आगच्छति, फ्रेञ्च् भाषां स्थापयति। आङ्ग्लभाषायाः आलिङ्गनं तु सर्वे कुर्वन्तः सन्ति। एवं संस्कृत अध्ययनक्षेत्रे भाषा कम् अंशम् अवलम्बते?
सर्वकारस्य नीतिम् अवलम्बते। तन्नाम मार्जारस्य शिरसि स्थापितः दीपः एव। यावत् मूषकः नागच्छति तावत् मार्जारः तिष्ठति। मूषकः आगतो वा मार्जारः पलायितः, दीपोऽपि नास्ति। एतादृश अस्थिरां व्यवस्थाम् अवलम्ब्य वयं संस्कृतभाषायाः रक्षणं कर्तुम् प्रयत्नं कृतवन्तः। कदा आरभ्य 2000 यावत् जनाः धनमिच्छन्ति, लाभमिच्छन्ति, प्रयोजनमिच्छन्ति। तस्मात् धनस्य अनुसरणं कृत्वा धावितवन्तः। वयमत्र रोदनं कुर्मः, अस्माकं विद्यालयान् प्रति छात्राः नागच्छन्ति, अस्माकं डिपार्ट्मेण्ट् पीडितं भविष्यति, तत्र जनाः सन्ति, अत्र जनाः न सन्ति। जनाः स्वयं नायान्ति, ते तु प्रयोजनं पश्यन्ति। यतः उद्योगार्थिनः सर्वदापि स्वकीयम् जीवनं पश्यन्ति। तर्हि संस्कृतविद्यालयाः विधीयमानाः सन्ति, संस्कृतविभागाः विधीयमानाः सन्ति इति सर्वत्र श्रूयते, इदानीमपि श्रूयते। एवं या अस्थिरव्यवस्था अस्ति तामवलम्ब्य वयं भाषायाः रक्षणं कर्तुं प्रयासं कृतवन्तः सहस्राधिकवर्षाणि यावत्। तेन वयं भाषायाः रक्षणं बहुधा कर्तुं न शक्तवन्तः। शास्त्राणि रक्षणीयानि, किन्तु अध्ययनमात्रतः शास्त्राणां रक्षणं न भवति इति कटुसत्यं यदस्ति तत् संस्कृतज्ञसमाजेन न अवगतं। तस्मात् संस्कृतस्य ह्रासः दिने दिने वर्धमानः अभवत्। संस्कृतभारत्या यदा एतत् सर्वं दृष्टं, संकल्पः कृतः एतस्य निदानं द्रष्टव्यं, तस्य निमित्तं चिकित्सा करणीया। तर्हि निदानं किं? सम्भाषणं। सम्भाषणं करोतु, भाषायाः रक्षणं भविष्यति। सामान्यः जनाः सम्भाषणं कुर्युः, गृहं प्रति आगच्छेत्, मातृभाषारूपेण संस्कृतभाषा तिष्ठेत्। यदि एतां व्यवस्थां कल्पयामः तर्हि भाषायाः रक्षणं भविष्यति। विशिष्य मातृभाषा इति एकं दिव्यम् औषधमस्ति। यदि अहं मम पुत्रं पाठयेयं तर्हि मम पुत्रः यां भाषाम् अहं पाठयेयं तया भाषया व्यवहारं करिष्यति। अनन्तरं तस्य पुत्राः जायन्ते, सः तान् यदि तां भाषां पाठयेत् तर्हि सा भाषा अनुवर्तते। यदि सः स्वपुत्रान् तां भाषां न पाठयेत् तर्हि मम गृहे सा भाषा दिवङ्गता भवति इति भाषायाः स्थितिः। इदानीं भवतां राज्ये भवन्तः पश्यन्तु, तत्र राज्यम् इदानीं महाराष्ट्रं चिन्तयामः। महाराष्ट्रे किं मराठीभाषिणः एव सन्ति? किं तेलुगुभाषिणः न सन्ति? किं तमिळुभाषिणः न सन्ति? सन्ति एव। ते कदा आरभ्य जीवनं कृतवन्तः स्युः? 50 वर्षाणि, 60 वर्षाणि, 100 वर्षाणि ते तत्र स्थितवन्तः स्युः। तस्मिन् गृहे सा भाषा जीवति। इदानीम् अत्र अस्माकं भाषाः कथं जीवन्ति? अस्माकं मातृभाषाः यतः वयं सम्भाषणं कुर्मः, वयं पुत्रान् पाठयामः, तस्मात् ताः भाषाः अत्र जीवन्ति। बाह्यव्यवहारः आङ्ग्लभाषया स्यात्, अन्यया भाषया स्यात्। अस्माकं मातृभाषा रक्षणीया, तस्मात् वयं तया भाषया व्यवहारं कुर्मः, तस्मात् सा मातृभाषा अस्माकं कुटुम्बेषु रक्षिता। यस्मिन् कुटुम्बे आङ्ग्लमोहकारणतः स्वमातृभाषा न बोधिता तस्मिन् कुटुम्बे सा भाषा दिवङ्गता एव। पूर्वं समग्रे भरतखण्डे संस्कृतं मातृभाषा आसीत्, किन्तु गृहेषु बोधनपरम्परा विलुप्ता अभवत्। तस्मात् एकैकस्मात् कुटुम्बात् भाषा निर्गता, अन्याः भाषाः आगताः। अद्यत्वे कस्मिन्नपि गृहे मातृभाषारूपेण संस्कृतं नास्ति। यदि भाषा रक्षणीया तर्हि मातृभाषा परंपरा अपि उज्जीवनीया। अतः संभाषणं करणीयं, मातृभाषारूपेण अपि संस्कृतभाषाया आयनं यदि कुर्याम तर्हि संस्कृतभाषां वयं रक्षितुं शक्नुयाम। एतत् एषः संस्कृतभारत्याः विश्वासः। एतत् भाषायाः रक्षणार्थं किमपि वस्तुतः करणीयमस्ति तर्हि एतदेव निदानम्, एतदेव दिव्यौषधम् इति संस्कृतभारत्याः विश्वासः। अतः वयं सर्वान् वदामः, सम्भाषणं करोतु।
सम्भाषणम् एक फ्याशन् विनोदार्थम् आनन्दार्थं सम्भाषणं करोतु इति न। सम्भाषणं करोतु आनन्दः प्राप्यते, किन्तु अस्माकमेव सम्भाषणम् एकं महत् परिवर्तनं कर्तुम् अर्हति इति संस्कृतभारती चिन्तयति। सर्वस्यापि तत्त्वस्य एकः आचारः आवश्यकः भवति। यथा भगवान् अस्ति निर्गुणः निराकारः। जनाः निर्गुणं निराकारं देवम् अवगन्तुं न शक्नुवन्ति। तस्मात् प्राचीनैः किं कृतम्? एकः आकारः कल्पितः, हस्तद्वयं पादद्वयं वेषः, हस्ते आभरणानि, पुरुषः महिला इति देवः देवी इति आकारः कल्पितः। वस्तुतः देवः एतेन क्रमेण अस्ति वा? देवः केनापि रूपेण न भवति। स निर्गुणः निराकारः, तस्य स्वरूपमेव वस्तुतः नास्ति। तर्हि वयं प्रतिदिनं देवं पूजयामः किल? सः देवस्य प्रतीकमिति वक्तुं शक्नुमः। प्रतीकपूजनद्वारा वयं देवम् अवगन्तुं प्रयासं कुर्मः। एवञ्च देवतत्त्वं ज्ञातुं, देवतत्त्वं प्राप्तुम् एकः मार्गः एवं प्रतीकरूपेण परिकल्प्यते। एवमेव संस्कृतमिति एकं तत्त्वमस्ति, संस्कृतभाषा इति एकं तत्त्वमस्ति। तत् प्राप्तुं, तत् तत्त्वं प्राप्तुं प्रतीकं किम्? अस्माकं दृष्ट्या सम्भाषणम्। अतः सम्भाषणं यदि कुर्मः तर्हि देवपूजातः यथा देवस्य प्राप्तिः भवितुमर्हति गच्छता काले, किन्तु पूजया मूर्तिपूजया बहु किमपि न भवति, श्रद्धा वर्धते, गच्छता कालेन अवगमनात् देवप्राप्तिः भवितुमर्हति। तद्वदेव सम्भाषणद्वारा संस्कृतमातुः प्राप्तिः, तस्य अवगमनम् इदं भवितुमर्हति इति संस्कृतभारत्याः चिन्तनं। तस्मादेव वयम् असकृत् वदन्तः स्मः संस्कृतेन सम्भाषणं करणीयमिति। ह्यः पद्मकुमारमहोदयः पृष्टवान्, अत्र कति जनाः संस्कृतेन एव सम्भाषणं कृतवन्तः इति। अनन्तरं 80% सम्भाषणं कति जनाः कृतवन्तः, 50% जनाः कति जनाः कृतवन्तः इति प्रश्नं कृतवान्। केचन हस्तमुन्नीतवन्तः। अतः अस्माकं स्थितिः का इति वयम् अवगच्छामः। मम प्रश्नः अस्ति, किमर्थम् एषा स्थितिरस्ति? कारणं स्पष्टं, सम्भाषणं करणीयमिति अस्माकं बुद्धिः अङ्गीकरोति, किन्तु मनः नाङ्गीकरोति। बुद्धेः अङ्गीकारः सरलः, मनसः अङ्गीकारः, हृदयेन अङ्गीकारः कठिनः। सर्वत्रापि एवमेव। तर्कम् उपस्थापयतु, बुद्धिः झटिति अङ्गीकरोति, किन्तु हृदयं तर्कं नाङ्गीकरोति। हृदयं तु अन्यां भाषां जानाति। हृदयस्यैव काचित् भाषा भवति। हृदयस्पर्शः अन्यः, बुद्धेस्पर्शः अन्यः। अत्र सूचना स्यात्, नियमः स्यात्, संस्कृतेनैव सम्भाषणं करणीयमिति कथनं स्यात्। इदं सर्वं किं निमित्तम् अस्ति? बुद्धेः निमित्तं सूचनाः सन्ति, आदेशाः सन्ति, नियमाः सन्ति। वयं बुद्ध्या अङ्गीकृतवन्तः एव, अस्माकं बुद्ध्या विरोधः नास्ति एव, वयं सर्वे अङ्गीकृतवन्तः। किन्तु हृदयं स्प्रष्टुं व्यवस्था अस्मिन् वर्गेपि दुर्बला अस्ति। वस्तुतः हृदयं प्रष्टुं कापि व्यवस्था बाह्या न भवति। हृदयं हृदयमेव स्पृशति। तदर्थम् अन्तः प्रेरणा आवश्यकी। अन्तः प्रेरणा जागरिता भवति चेत् भाषा हृदयं स्प्रष्टुमर्हति। अतः संस्कृतेन सम्भाषणं करणीयम् इति भावं कोऽपि अस्माकम् उपरि आरोपयितुं न शक्नोति। अश्वः जलपर्यन्तं नेतुं शक्यः, अन्ततो गत्वा जलं केन पातव्यम्? अश्वेन पातव्यम्। यदि पिपासा अस्ति तर्हि अश्वः जलं पिबति। नदीपर्यन्तं मां नीतवन्तः इति कारणतः अश्वः जलं न पिबति, पिपासा आवश्यकी। एवम् आदेशः, सूचना, सम्भाषणं किमर्थं न क्रियते इति प्रश्नाः एते सर्वेपि बुद्धिसम्बद्धाः प्रयासाः सन्ति, किन्तु हृदयसम्बद्धः यः प्रयासः आवश्यकः सः अस्माकम् अन्तरङ्गतः उद्बुद्धः भवेत्। यथा पिपासा अन्तः उद्बुध्यते तद्वदेव
संस्कृतेन सम्भाषणं करणीयम् इति भावः अंतरंगात् उद्भूतश्चेत् वयं संस्कृतेन सर्वदा सम्भाषणं कर्तुं शक्नुयामः। अन्यथा कक्षायां संस्कृतम् अङ्गीकुर्मः, कक्षातः बहिः अरे वयं स्वतन्त्राः, बहिः किमर्थं संस्कृतेन वक्तव्यम् इति वयं न पृच्छेम। अस्माकं बुद्धिः पृच्छति, मनः पृच्छति, उत्तरं न प्राप्यते, अतः संस्कृतं सर्वदा न निर्गच्छति। यावत् मनः एतादृशम् उत्तरं न प्राप्नुयात् तावत् वयं सर्वदा संस्कृतेन वक्तुं न शक्नुयाम। अतः अस्माकं पुरतः एकं प्रश्नचिह्नं, महत् प्रश्नचिह्नम् अस्ति, संस्कृतेन किमर्थं वक्तव्यम्। अहं वादान् घण्टाः यावत् वदेयं तर्हि सर्वमपि कः गृह्णाति, बुद्धिः गृह्णाति, मनः नाङ्गीकरोति, तर्हि वयं संस्कृतेन वक्तुं न शक्नुयाम एव। औपचारिकरूपेण किञ्चित् कुर्यामः, किन्तु औपचारिकाः व्यवहाराः, ऐच्छिकाः व्यवहाराः संस्कृतसम्भाषणस्य कारणानि न भवन्ति। यावत् संस्कृतम् ऐच्छिकं भवेत् तर्हि अस्माकं मुखात् संस्कृतभाषा न निर्गच्छति। यावत् अनिवार्यं भवति तर्हि संस्कृतभाषा निर्गच्छति। कक्षायाम् अनिवार्यमस्ति, तस्मात् कक्षायां किञ्चित् वदेम, किन्तु बहिर्गत्वापि संस्कृतेन वक्तव्यमिति यद्यपि नियमः स्यात्, किन्तु संस्कृतेन न उक्तं। किं मम शिरसः छेदः क्रियते वा? न क्रियते। अहम् इच्छामि, प्रयासं करोमि, मम क्लेशाः सन्ति, मम क्लेशान् कः अवगच्छति? शब्दाः न स्फुरन्ति, वाक्यानि न स्फुरन्ति, अतः अहं बहु कष्टमनुभवामि। किमर्थम् एतावत् सर्वं कष्टम् अनुभोक्तव्यं? मम भावान् अभिव्यञ्जयितुम् अहं वेगेन वक्तुम् इच्छामि, अभिप्रायान् प्रकाशयितुम् इच्छामि, तदर्थं माध्यमम् आवश्यकं, तदर्थम् अन्या भाषा अस्ति, संस्कृतेन एव कष्टेन एव किमर्थं मया वक्तव्यम् इति प्रश्नाः बहवः भवन्ति। तर्हि संस्कृतं मास्तु, अन्या भाषा इति वयं गच्छामः। एवं सामर्थ्यवन्तः अपि वयं कदाचित् संस्कृतेन न वदेम, तर्हि कारणम् एतदेव। यावत् अन्तरङ्गसंस्कारः न भवेत् तावत् अस्माकं मुखात् सर्वदा संस्कृतं न आगच्छेत्। यावत् सर्वे अथवा बहवः संस्कृतेन निरन्तरं न वदेयुः तावत् अमेरिकादेशे संस्कृतभारत्याः अथवा संस्कृतस्य महान् विकासः न भवेत्। औपचारिकरूपेण, प्रदर्शनरूपेण किञ्चित् तत्र एतादृशवर्गाः भवन्ति, एतत् सर्वं प्रचलेत्, किन्तु अस्मिन्नपि भूखण्डे वयं संस्कृतं प्रतिष्ठापयितुम् इच्छामः, अथवा अस्मिन्नपि न, यत्र भारते संस्कृतं वयं स्थिरतया रक्षितुम् इच्छामः, पालयितुम् इच्छामः, तर्हि किं करणीयं? हृदयेन अङ्गीकृतवन्तः जनाः केचन आवश्यकाः। यावत् ते जनाः अधिकाः न भवन्ति तावत् वयम् एतां संस्कृतभाषां रक्षितुं न शक्नुमः। अतः प्रश्नः अयमस्ति, संस्कृताय वयं किं दातुं शक्नुयामः? किम् एषा भाषा मम जीवने अनिवार्या भवितुमर्हति किम्? आमिति उत्तरं यदि वयं प्राप्नुयामः तर्हि संस्कृतेन सर्वदा व्यवहारः भवितुमर्हति। तस्य तात्पर्यम् अन्यया भाषया न वक्तव्यमिति न। यः संस्कृतं न जानाति तेन सह अन्यया भाषया वदतु। प्रश्नः कुत्र अस्ति? रामोपि संस्कृतं जानाति, कृष्णोपि संस्कृतं जानाति, किन्तु रामकृष्णौ यदा मिलतः परस्परम् अन्यया भाषया व्यवहारतः, तत्र क्लेशः अस्ति। इदानीं रामः संस्कृतं जानाति, गोविन्दः संस्कृतं न जानाति, तयोः सम्भाषणम् अन्यया भाषया भवतु, मम आक्षेपः नास्ति। किन्तु रामः कृष्णश्च संस्कृतं जानीतः, किन्तु तौ संस्कृतेन न वदतः। अत्र क्लेशः अस्ति, मनसः क्लेशः अस्ति। एषः क्लेशः अन्तरङ्गे विद्यमानं कण्टकम्, अवरोधः, एतद् यावत् न अपनीयेत तावत् संस्कृतस्य विकासः अत्रापि भवितुं नार्हेत्, कुत्रापि भवितुं नार्हेत्। अहम् एकम् उदाहरणं श्रावयितुम् इच्छामि, उदाहरणद्वयं श्रावयितुम् इच्छामि। अहं जीवने सर्वदापि स्मरामि, संस्कृतसम्भाषणविषये बद्धादरता नाम कीदृशी भवेत्, संस्कृतेन सम्भाषणं करणीयम् इत्यस्य उदाहरणद्वयम्।
एकमुदाहरणम्, एका भगिनी आसीत्। सा यदा किञ्चित् कष्टं भवति सामान्यतया राम कृष्ण इति देवनाम स्मरामः, तथा लघुवेदना इति भवति भगवान् भगवान् इति वदति स्म। सा भगिनी कदाचित् बोधिता, भगिनी भगवान् इति प्रथमाविभक्ति सम्बोधनं तु भगवन् इति वक्तव्यम् इति सा बोधिता। अनन्तरकाले सर्वदा यदा कष्टं भवति भगवन् भगवन् इति सा वदति स्म। एवमभ्यासः जातः। कदाचित् मध्यरात्रे 12:00 तस्य सायङ्कालದ उदरवेदना आसीत्। मध्यरात्रे उदरवेदना अत्यधिका अभवत्। सोढुं न शक्नोमि, अहं मृता भवामि भगवन् भगवन् अहं मृता भवामि इति वदन्ती आसीत्। बेङ्गलूरुनगरादिषु मध्यरात्रे वैद्यस्य आनयनं क्लेशाय, सर्वकारीयचिकित्सालयं प्रत्येव गन्तव्यम्, अन्यथा धनमस्ति, प्रैवेट् चिकित्सालयेषु अद्यत्वे व्यवस्था अस्ति। एषा घटना किञ्चित् प्राचीना, अतः मध्यरात्रे वैद्यः द्रष्टव्यश्चेत् आटोयानं न लभ्यते, तर्हि कार्यानम् आवश्यकम्, अथवा पादाभ्यां गन्तव्यं। महती वेदना अस्ति, तर्हि कार्यानस्य व्यवस्था चिन्तनीया, कश्चन सुहृत् एवं प्रष्टव्यः। अतः कश्चन तत्र बालकः आसीत्, तस्मिन् गृहे जनाः प्रेषितवन्तः, गत्वा तम् उक्त्वा आगन्तुं वदतु इति। सः सैकल्यानेन उपस्थितवान्। मध्यरात्रकारणतः आरक्षकः तं गृहीतवान्। मध्यरात्रे भवान् कुत्र गच्छति? सैकल्यानेन। सः बहु विवरणं करोति, आगच्छतु स्टेशन् आगच्छतु, तत्र सर्वं विवरणं करोतु इति सः आरक्षकः तं स्टेशन् नीतवान्। अयं कार्यानस्वामिनं आनेतुं गतवान् बालः न दृश्यते। अत्र एतस्याः भगिन्याः वेदना वर्धमाना अस्ति। प्रायः एतस्मिन् काले अहं मृता भवामि इति वदन्ति घण्टाद्वयं यावत् सा वेदनया क्रन्दनं कुर्वती आसीत्। अहं पश्यन् आसम्, एकवारमपि सा भगवन् इति शब्दं न त्यक्तवती, अशुद्धं रूपम् एकवारमपि न उक्तवती। घण्टाद्वयं यावत् सहस्रवारं भगवन् भगवन् इति उक्तवती स्यात्, किन्तु एकवारमपि अशुद्धं रूपं तस्याः मुखतः नागतम्, अन्यशब्दाः नागतम्। तन्नाम वेदना अस्ति, किं भवति किमपि नावगच्छति, किन्तु मुखात् एकैव शब्दः सः बोधितः भगवन् भगवन् इति शब्दः। तस्मात् तादृशप्रसङ्गे प्राणोत्क्रणप्रसङ्गः इति वक्तुं शक्येत, तस्मिन्नपि तु प्रसङ्गे तस्याः मुखात् तु भगवन् इति सम्बोधनरूपमेव आगतं, यतः सा सम्भाषणम् इच्छति स्म। अन्य उदाहरणं श्रावयामि। अस्माकं कश्चन कार्यकर्ता अध्यापकः केनापि कारणेन तस्य वैकल्यम् अभवत्, मेण्टल् पेशेण्ट् अभवत्। किञ्चित् कालं किञ्चित् सामान्यस्थितिः आसीत्, सः तु निर्धनः, अतः योग्यचिकित्सा न कृता। अतः यदा पूर्णिमा इत्यादि दिनानि यदा आगच्छन्ति, तेषु दिनेषु तस्य मतिवैकल्यम् अधिकं भवति स्म। सः ब्रह्मचारी, बेङ्गलूरुनगरे वसति स्म। यदा मतिवैकल्यम् अधिकं भवति, सः किमपि भाषते, परस्परसम्बन्धाः न भवन्ति, निरन्तरं वदन् भवति सः। यदा एतादृशप्रसङ्गेषु सः अस्माकम् अक्षरकार्यालये अपि आगच्छति स्म। मतिवैकल्यम् अस्ति, तस्य व्यवहारान् दृष्ट्वा एव ज्ञायते अयं मतिविकलः इति। सर्वे तं प्रेषयितुम् इच्छन्ति कार्यालयजनाः, अहं प्रेषयितुं न इच्छामि स्म। किमर्थम् इत्युक्ते अक्षरं प्रति आगमनानन्तरं मतिविकलः सः किं वदति इति सोऽपि स्वयं न जानाति, किमपि वदन् भवति, किन्तु एकवारमपि सामान्यतः घण्टां यावत् सः तिष्ठति स्म अक्षरे। एतेषु दिनेषु घण्टां यावत् स्थित्वापि एकमपि अन्यभाषावचनं तस्य मुखात् अक्षरे न निर्गच्छति स्म। कथं तस्य बुद्धौ तथा जायते इति अहं तु आश्चर्यम् अनुभवामि स्म। अयं संस्कृतशिक्षकः मतिविकलः, किं वदामि किं न वदामि इति सः न जानाति। कानिचन शिबिराणि चालितवान् स्यात्, किन्तु अक्षरे संस्कृतेन एव वक्तव्यमिति कश्चन बोधः मनसा अङ्गीकाराय अस्ति। अक्षरं प्रति आगमनानन्तरं तस्य सर्वाणि वचनानि संस्कृतेन भवति। घण्टां यावत् तिष्ठति, भवतु तस्य मुखात् अन्यभाषा आगच्छति वा इति। एकं तु तस्य विषये स्नेहः,
यद्यपि भ्राता एव अस्ति, वयं किमपि कर्तुं न शक्नुमः, गृहजने चिकित्सा करणीया, एतादृश तरुणस्य जीवनम् एवं भवति, दुःखं भवति स्म। किन्तु अहं पश्यामि स्म, घण्टां यावत् सः अक्षरे तिष्ठति स्म। एकवारं प्रायः एतादृशी घटना 7 वारम् 8 वारम् अभवत्। एकवारमपि सः संस्कृतेतरभाषया अक्षरे सम्भाषणं न कृतवान्। असम्बद्धानि वचनानि, किन्तु सर्वाणि संस्कृतभाषया आसन्। अनन्तरं सः ग्रामं गतवान्, ग्रामे कापि चिकित्सा कृता। इदानीं सः स्वस्थ एव अस्ति, सामान्यस्वस्थः अस्ति। उत्तमचिकित्सा चेत् पूर्वज्जीवनं कुर्यात्। इदानीं पूर्वज्जीवनं नास्ति, किन्तु उत्तमजीवनं सः कुर्वन् अस्ति। किन्तु 7-8 वारं सः अक्षरम् आगत्य घण्टाः यावत् स्थितवान्, तथापि तस्य मुखात् एकवारमपि संस्कृतेतरभाषाशब्दाः नागताः। अहं तं दृष्ट्वा नतमस्तकः अभवम्। घटनाद्वयमपि अहं किमर्थम् उदाहृतवान्, संस्कृतेन सम्भाषणं करणीयमित्यस्य या श्रद्धा अस्ति, तयोः उभयोः एतादृशः भावः सन्ति, किन्तु उभयोरपि अन्तरङ्गे सा श्रद्धा आसीत्। तस्मात् एतादृश कष्टस्थितौ, एतादृश बुद्धिहीनस्थितौ अपि ताभ्यां द्वाभ्यामपि संस्कृतसम्भाषणं परित्यक्तं न परित्यक्तम्। अहं पृच्छामि, किम् एतां स्थितिं बद्धादरतां संस्कृतेन एव वक्तव्यम् इति अंशं वयं हृदयेन अङ्गीकर्तुं शक्नुयामः किम्? अस्माभिः सर्वैरपि आत्मा प्रष्टव्यम्, अंतरंगं प्रष्टव्यम्। किम् अहं संस्कृतेन एवदन्तरं वक्तुं शक्नुयाम्? यदि अस्मासु केचन अथवा अस्मादृशाः अन्ये केचन एतस्य उत्तरं प्राप्तुं शक्नुयुः, तर्हि संस्कृताय वस्तुतः अस्माभिः किमपि दत्तं भवितुमर्हति। अन्यथा तु यदि एतस्य उत्तरं वयं प्राप्तुं न शक्नुयामः, तर्हि संस्कृताय बहु किमपि दत्तं न भवेत्। महाभारतस्य एकं प्रसङ्गम् अहं स्मर्तुम् इच्छामि। तत्र एतत् महाभारते विद्यमानं न, महाभारते विद्यमानाः बह्व्यः कथाः अन्यत्रापि श्रूयन्ते। तादृशी एका कथा महाभारतस्य अन्ते कौरवाः सर्वे दिवङ्गताः, एवं महाभारतयुद्धं समाप्तं। तदानीं भगवतः श्रीकृष्णस्य चिन्तनम् आगतं। यतोहि जनास्तु निरन्तरं दिवङ्गताः सन्ति, सर्वत्र दुःखस्य वातावरणमस्ति। अतः युद्धं समाप्तम् इति कारणतः कौरवाः पाण्डवाः इति भेदोपि अपगतः इति वक्तुं शक्नुमः। इदानीं ये दुःखपीडिताः सन्ति तेषां सान्त्वनम् इति भगवतः कृष्णस्य चिन्तनं। सः उपविश्य चिन्तितवान्, अत्यधिकं दुःखं कस्य स्यात्? तेन एषा स्मृता, गान्धारी स्मृता। यतोहि तस्याः 100 पुत्राः आसन्, 100 पुत्राः दिवङ्गताः सन्ति। इदानीं सा पूर्वं तु नेत्रबन्धनं कृतवती आसीत्, सा इदानीं कस्यां स्थितौ स्यात्? यद्यपि कौरवाणां माता अस्ति, तथापि तस्याः महत् दुःखं स्यात् इति सः चिन्तितवान्। तस्याः अन्तःपुरं गतवान् तां सान्त्वयितुं। गान्धार्या सह गान्धारी आसीत्, तस्याः हस्तं स्वहस्तेन गृहीत्वा प्रीत्या सः सम्भाषणं कृतवान्। अनन्तरं सम्भाषणात् तस्यापि किञ्चित् दुःखम् उपशान्तं। तदनन्तरं श्रीकृष्णः एकं प्रश्नं पृष्टवान्, गान्धार्ये भवती तु अन्धा नासीत्, विवाहानन्तरं भवती वस्त्रपट्टिकया कृत्रिमम् अन्धत्वं प्राप्तवती। एतेन व्यवहारेण भवती सन्तुष्टा किम् इति सः एकं प्रश्नं पृष्टवान्। गान्धारी तदानीं स्वकीयम् अन्तरङ्गं निवेदयति। विवाह तारुण्यकालः आसीत्, पतिः अन्धः आसीत्, तस्मात् अहं महापतिव्रता भवितुम् इष्टवती, तस्मात् वस्त्रपट्टिकया नेत्रबन्धनं कृतवती। तस्मात् मम महान् सन्तोषः, अहम् एका उत्तमा पतिव्रता, जगति मादृशी पतिव्रता नास्ति इति एकः गौरवभावः मयि उत्पन्नः। तदानीं महान् आनन्दः आसीत्। अनन्तरकाले अयम् आनन्दः क्रमेण क्षीणः जातः। किमर्थम्? एतस्याः पतिः चिन्तयति,
पत्नी पतिता किम् इच्छेत्? प्रीतिम् इच्छेत्। किन्तु एतस्याः पतिः चिन्तयति मम पतिव्रता मम पत्नी महापतिव्रता अस्ति, अतः तां दूरादेव नमस्करोतु। तस्याः सख्याः सन्ति, आत्मीयाः सख्याः सन्ति। सख्याः किं दद्युः? स्नेहं दद्युः। ताः चिन्तयन्ति अस्माकं गान्धारीवर्या महापतिव्रता अस्ति, तदा तस्याः दूरतः एव नमस्कुर्वन्ति। 100 पुत्राः गान्धारी वदति मम 100 पुत्राः आसन्, ते सर्वे पुत्राः किं कृतवन्तः? अस्माकं माता महापतिव्रता अस्ति, नमस्कृतवन्तः। एवं सर्वत्र नमस्कारः नमस्कारः आदरः आदरः। किन्तु गान्धारी वदति मम हृदयं पतिप्रीतिमिच्छति, सखीप्रीतिमिच्छति, पुत्राणां प्रीतिमिच्छति, प्रीतिः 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 इति मम हृदयं सर्वदा वदति, किन्तु मम जीवने सा प्रीतिः न प्राप्ता एव। इदानीं भवान् कृष्णः आगत्य मम पार्श्वे उपविश्य प्रीतिं दर्शयन् अस्ति। मम जीवने विवाहोत्तरं प्राप्ता प्रीतिः एषा एव इति गान्धार्या कथा। संस्कृतमातुः अपि एषा एव स्थितिः। सा किम् इच्छति? गान्धारी कथां विस्मरामः, किन्तु प्रीतिः या अस्ति। संस्कृतमातुः का इच्छा अस्ति? पुत्राणां प्रीतिमिच्छति सा। किन्तु वयं किं कुर्वन्तः स्मः? संस्कृतभाषा श्रेष्ठा भाषा, संस्कृतभाषा दिव्या भाषा, संस्कृतभाषा देवानां भाषा इति पूजां कुर्वन्तः स्मः, नमस्कारं कुर्वन्तः स्मः, आराधनं कुर्वन्तः स्मः। किन्तु संस्कृतभाषा तद् न इच्छति। संस्कृतमाता प्रीतिमिच्छति। भवन्तः मम पुत्राः भवितुमर्हन्ति वा? पुत्राः वयं प्रीतिं कथं दर्शयितुं शक्नुयामः? मम तु भावः अस्ति सम्भाषणद्वारा एव वयं प्रीतिं दर्शयितुं शक्नुयामः। अस्मान् सर्वदा पृच्छति, अस्मादशान् सर्वान् पृच्छति किं भवन्तः प्रीतिं दातुं शक्नुवन्ति वा? वयं प्रीतिं दातुं न इच्छामः, वयं तु नमस्कारं कर्तुम् इच्छामः। तर्हि संस्कृतमाता इह जन्मनि सन्तुष्टा न भवेत्। भाषायाः रक्षणस्य आवश्यकता अपि सम्भाषणद्वारा अस्ति। संस्कृतमातुः अपेक्षापि सम्भाषणरूपा प्रीतिः मम आवश्यकी इति अस्ति। अतः सर्वैरपि अस्माभिः अन्तरङ्गं प्रष्टव्यम्। अहं संस्कृतमात्रे यद् दातुमर्हामि, यस्य निमित्तं एक वराटिकामात्र धनस्यापि व्ययो नास्ति, यस्य निमित्तं पार्थक्येन समयः कल्पनीयः नास्ति, यस्य निमित्तं पाण्डित्यं सम्पादनीयं नास्ति, यस्य निमित्तं कोऽपि व्ययः नास्ति, यस्य निमित्तं इच्छामात्रं पर्याप्तं, तत् सम्भाषणम् अहं कर्तुं शक्नुयाम् उत न? अयमेव प्रश्नः अस्ति। यदि शक्नुयाम् इति अन्तरङ्गं वदेत् तर्हि अस्माकं मुखतः सर्वदा संस्कृतं निर्गच्छेत्। अयं प्रश्नः केवलं भवति पुनः पुनः बाधते, अस्माकम् अन्तरङ्गम् उत्तरं न प्राप्नोति चेत् अस्माकं मुखतः संस्कृतसम्भाषणम् औपचारिकरूपेण नियमानां कारणतः निर्गच्छेत्। एतेन संस्कृताय वयं किमपि दत्तवन्तः न स्याम। मम तु भवत्सु महान् विश्वासः अस्ति। एवम् अस्मासु केचन वा पासिटिव् रूपेण उत्तरं दद्युः। यतोहि संस्कृतभारत्याः विकासस्य मूलं कारणम् एतदेव। बहवः स्वजीवने उत्तरं प्राप्तवन्तः, आम् अहं दातुम् अर्हामि, अहं दातुम् इच्छामि, अहं दातुं सज्जः अस्मि इति सङ्कल्पं कृतवन्तः। तदनन्तरं संस्कृतभारत्याः विकासः अभवत्। कश्चन मानसिकक्लेशः भवितुमर्हति, अहम् अङ्गीकरोमि। सः सोढश्चेत् मानसिकक्लेशः कश्चन, अन्यस्य सर्वस्य त्यागः, संस्कृतस्य एव स्वीकारः, सम्भाषणस्य एव स्वीकारः इत्यत्र काचित् सज्जता आवश्यकी स्यात्। तादृशी सज्जता अस्ति चेत् सामान्यसामर्थ्यवन्तः सर्वेपि संस्कृतमात्रे एतादृशम् एकम् उपायनं दातुं शक्नुवन्ति। यदि वयं सर्वे तादृशम् उपायनं दातुं शक्नुयामः तर्हि संस्कृतमातुः मुखं यद् विकसितं भवेत्, यद् आनन्दयुक्तं भवेत्, तदहं वर्णयितुं न शक्नुयाम् इति भासते सर्वेभ्यः।